श्री भैरव अनुज महेश्वर महामहाकाल अधीश्वर यो जीवनाथोत्र विराजमाना श्री भैरवं शरणं प्रपद्ये। यो जीवनाथोत्र विराजमाना श्री भैरवं शरणं प्रपद्ये। पद्मासनासीनं पूर्वरूपं महेन्द्र चर्मोपरि शोभमानं गदापासन चक्रचिह्नं श्री भैरवं तं शरणं प्रपद्ये। गदापासन चक्रचिह्नं श्री भैरवं तं शरणं प्रपद्ये। यो रत्नगौरश्च चतुरभुजश्च पुरः स्थितोद्भासितान् पात्र भोजन भूयो अमितचित्रमयो श्री भैरवं तं शरणं प्रपद्ये। भोजन भूयो अमितविक्रमयो श्री भैरवं तं शरणं प्रपद्ये। रुद्राक्षमाला कलिकाङ्गरूपं त्रिपुण्डयुक्तं शशिबालशुभ्रं जटाधरं स्वं महाकां श्री भैरवं तं शरणं प्रपद्ये। जटाधरं स्वं महाकां श्री भैरवं तं शरणं प्रपद्ये। यो देवदेवोऽस्ति परः पवित्रः भुक्तिश्च मुक्तिश्च ददाति नित्यं। योऽनन्तरूपः सुखदो जनानां श्री भैरवं तं शरणं प्रपद्ये। योऽनन्तरूपः सुखदो जनानां श्री भैरवं तं शरणं प्रपद्ये। यो बिन्दुनाथोऽखिलनागनाथः श्री भैरवी नागनाथः महद्भूतो उत्पत्त्या परेशः श्री भैरवं तं शरणं प्रपद्ये। महद्भूतो उत्पत्त्या परेशः श्री भैरवं तं शरणं प्रपद्ये। ये योगिनो ध्यान परानितान्तं स्वान्तस्थनिशां जगदीश्वरं वै पश्यन्ति पारं भवसागरस्य श्री भैरवं तं शरणं प्रपद्ये। पश्यन्ति पारं भवसागरस्य श्री भैरवं तं शरणं प्रपद्ये। धर्मं ध्वजं शङ्कररूपमेकं शरणमित्थं भुवनेषु सिद्धं द्विजेन्द्रपूज्यं विमलं त्रिनेत्रं श्री भैरवं तं शरणं प्रपद्ये। द्विजेन्द्रपूज्यं विमलं त्रिनेत्रं श्री भैरवं तं शरणं प्रपद्ये। भैरवाय यह श्रद्धा भक्ति सुमंत्रा सायं प्रातः पठे नित्या शाय सुखी भवे।